सच्चिदानन्द परब्रह्मा पुरुषोत्तम परमात्मा श्रीभगवती समेत श्रीभगवते नमः। नमस्कार। श्री भगवती भगवान शरण। ଶ୍ରୀ ଭଗବତୀଙ୍କର ପାଦକୁ ପଙ୍କଜ ଶ୍ରୀ ବ୍ରହ୍ମାଣ୍ଡର ଜଗଜ୍ଜନନୀଙ୍କର ଅଷ୍ଟୋତ୍ତର ଶତନାମାବଳୀ ତନ୍ତ୍ରୋକ୍ତ ଦେବୀ ସପ୍ତମ ଶ୍ରୀ ଦୁର୍ଗାଙ୍କର ନାମ ଏଠି ସ୍ମରଣ କରିବାକୁ ଯାଉଛି। ଏଇ ନାମ ଯିଏ ଯେକୌଣସି ଜାଗାରେ ଶ୍ରୀ ଭଗବତୀଙ୍କର କୁଙ୍କୁମରେ ଅଭିଷେକ କରାଯାଏ, ଶ୍ରୀ ଭଗବତୀ ସ୍ୱୟଂ ପ୍ରସନ୍ନ ହୋଇ ବର ଦେଇଥାନ୍ତି। ସେଇ ମନ୍ତ୍ରକୁ, ସେଇ ଦୁର୍ଗା ମନ୍ତ୍ରକୁ ତନ୍ତ୍ରୋକ୍ତ ଦେବୀ ସପ୍ତମ ମନ୍ତ୍ର ଆଜି ମୁଁ ପଢ଼ିବାକୁ ଯାଉଛି। ଆପଣମାନେ ସମସ୍ତେ ଶୁଣନ୍ତୁ। ତନ୍ତ୍ରୋକ୍ତ ଦେବୀ ସପ୍ତମୀ। नमो देवी महादेवी शिवाय सततं नमः। नमः प्रकृतिभद्राय नित्याय प्रणतं स्मरा रुद्राय नमो नित्याय गोशिष्ठत्रे नमो नमः। ज्योत्स्नाय चन्द्ररूपिण्ये सुखाय सततं नमः। कल्याणसम्बुद्धे नित्यपूर्णे नमो नमः। नवरत्रे गुरुत्वं लक्ष्मी सर्वान्यतो नमो नमः। दुर्गाय दुर्गकराय ताराय सर्वकारिण्ये कृष्णाय रुद्राय सततं नमः। अतिसौम्यातिरुद्राय नतास्ते नमः। नमो जगत्प्रतिष्ठाय देवी नमो नमः। या देवी सर्वभूतेषु विष्णुमाया संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चैतन्यविधीयते नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मित्ररूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु सदारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु उषारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु यान्त्रिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रायणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै देवी नमो नमः इति रूपेण या तद्व्याप्य पिता जगत् नमस्तस्यै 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 नमो नमः। ॐ जय बोल श्री भगवती दुर्गा माँ की जय। जय बोल जगत माता की जय। जगत जननी की जय। जय बोल परम ज्योति स्वरूपिणी जगत।